सन्देहः अस्ति अत्र अद्य मुद्रणं भवति वा न इति द्रक्ष्यामः। हा, तर्हि अत्र किं प्रथमद्वितीयसदस्येषु किं किं भवितुम् अर्हति क ख इति क वर्गस्य वर्णद्वयम्, अनन्तरं च छ च वर्गस्य वर्णद्वयम्, अनन्तरं ट ठ उत्तमं, त थ उत्तमं, प फ अत्र दत्तमस्ति। तान् विहाय श श स इति अस्माभिः अद्य एव दृष्टमस्ति। सत्यं? तर्हि खर् प्रत्याहारे ये वर्णाः सन्ति तेषां सर्वेषाम् अत्र योजना भवति। सत्यं? सर्वेषां खर् वर्णानाम् अत्र योजना अस्ति वा नास्ति? कोऽपि वर्णः अवशिष्टः अस्ति वा एतान् विहाय खर् प्रत्याहारस्य? नास्ति। स्पष्टं वा तद्? हा, तर्हि अत्र किं किं कार्यं दत्तमस्ति? यदि क ख अस्ति चेत् किं? क वदति? स्मिता महोदय वदतु। म्यूट् मध्ये अस्ति प्रायः सा। महोदय प्रश्नः कः? प्रश्नः अस्ति अत्र विसर्गात् परं यदि क अथवा ख अस्ति चेत् कार्यं किं भवति? उपद्मानीयः। उपद्मानीय, उत्तमं। जिह्वामूलीयः। जिह्वामूलीय। किमपि परिवर्तनं न भवति, विसर्गः तथैव तिष्ठति। हा, तत्र विकल्पः अस्ति। एकस्मिन् पक्षे विसर्गः यथा पूर्वं तिष्ठति, अन्यस्मिन् पक्षे यद्यपि अत्र अर्धखकारस्य लेखनं कृतवान् तथा न, अत्र जिह्वामूलीयः इति कश्चन भेदः। तत्र प्रायः अर्धविसर्गरूपं लेखनं दृश्यते। तर्हि अत्र खकार इति मा चिन्तयतु। एतां पत्रिकाम् अहं बहुकालात् पूर्वं प्रेषितवान्, तदानीं जिह्वामूलीयस्य उपद्मानीयस्य विस्तारेण पठनं न अभवत्। तर्हि अत्र द्वितीयपक्षे किं जिह्वामूलीयः इति चिन्तयन्तु कृपया। स्पष्टं? तर्हि ककार खकारे परे किं भवति? पुनरेकवारं वदतु स्मिता महोदय। विसर्गस्य ककारः व खकारे परे विसर्गः किं भवति? जिह्वामूलीय भवति विकल्पेन। उत्तमं। यदि तथैव पकार फकार अस्ति चेत् किं भवति? तथापि उपद्मानीयः भवति। तथैव यथा ककार ककार खकारयोः परे या स्थितिः समानदृशी एव अत्रापि स्थितिः। अत्र कश्चन भेदः। अत्रत्य यः विसर्गः अस्ति अर्धविसर्गः, तस्य उपद्मानीयः इति अन्यत् नाम अस्ति। तस्य उच्चारणमपि भिन्नः। लेखनसमये तु न कोऽपि भेदः। तर्हि उच्चारणसमये तस्य अर्धफकारवत् उच्चारणम्, अत्र अर्धखकारवत् उच्चारणम्। स्पष्टम्? तर्हि अग्रे एतस्य विषये कस्यचित् कोऽपि प्रश्नः? अस्तु, अग्रे किं भवति? अत्र च छ अस्ति चेत् किम्? इदानीं विद्या महोदय वदतु। प्रथमं यदि कर्वर्णः अस्ति चेत् श्चुत्वसन्धि भवति। प्रथमं श्चुत्वसन्धि भूत्वा प्रथमं विसर्गस्य स्थाने सकारः अस्ति तस्मिन् अनन्तरं सकारस्य स्थाने यदि छ छ अस्ति चेत् षकारः भविष्यति। केन सूत्रेण? विकल्पेन किमपि न।
नित्यमस्ति एतत् कार्यं। स्तोहोश्चुनाश्चुः। बहु उत्तमं। तर्हि अत्र किं भवति? जयकृष्णमहोदय वदतु, अत्र किं कार्यम्? अनन्तरं शुत्वसन्धिः भूत्वा सकारस्य शकारः आदेशः भवति। तर्हि आरम्भे प्रथमं सोपानं किम् एतस्यां स्थित्यां? विसर्गस्थाने द्वितीय वा टकार? आमाम्, अत्र सोपानद्वयं भवति, तत्र सोपानद्वयम् अस्ति। प्रथमं सोपानं किं? विसर्गस्य स्थाने? विसर्गस्य स्थाने सकारः आदेशः। उत्तमम्। अनन्तरं सकारस्य शकारः ष्टुत्वसन्धि भूत्वा। आम्, तस्य सूत्रं किम्? ष्टुनाष्टुः। उत्तमम्, ष्टुनाष्टुः। तर्हि अग्रिमं शैलजा पेमाराजु महोदय वदतु, अत्र किं भवति? विसर्गस्थाने सकारः आगच्छति। अनन्तरं किमपि? अनन्तरं किमपि न, बालस्तत्र। उत्तमं। तर्हि सकार एव तिष्ठति, तस्य किमपि परिवर्तनं न भवति, अन्यत् निमित्तमेव नास्ति, तस्मात् कारणात् किमपि कार्यं न भवति। एतत् वर्गीयव्यञ्जनानां कार्यं। प्रथमद्वितीयसदस्योः वर्गीयव्यञ्जनयोः एतादृशं कार्यम्। तस्मादनन्तरं युबि महोदय वदतु, अत्र किं भवति? अत्र प्रथमसोपाने तु सकार एव। तदनन्तरं विकल्पेन कोऽपि अन्यत् परिवर्तनं नास्ति। विकल्पेन अत्र पश्यतु, यत्र शीतलमस्ति तत्र किं? विकल्पद्वयं। प्रथमे पक्षे विसर्गः यथा पूर्वं तिष्ठति। विसर्गस्य किमपि न जातः अत्र प्रथमे पक्षे। द्वितीये पक्षे शकारस्य प्रभावेन विसर्गस्य स्थाने शकार एव, अर्धशकार इति न, शकार एव आगच्छति। लेखनसमये अर्धशकारवत् दृश्यते, किन्तु अत्र शकार। स्पष्टम्? परन्तु प्रथम सोपानं तु सकार आगच्छति। अत्र नास्ति। विसर्ग यथा पूर्वमस्ति अत्रापि विसर्गः एव। न विकल्पेन द्वितीये पक्षे आमां, यदि मध्ये प्रथम तु सकार आगच्छति। आमाम्, अस्तु अस्तु, तर्हि तथा मा चिन्तयतु। यदा सूत्राणि द्रक्ष्यामः इदानीमेव, अद्यैव स्पष्टता भवेत्। अत्र एकस्मिन् पक्षे विसर्गः, द्वितीयपक्षे मध्ये किं सोपानम् इति उत्तमः प्रश्नः भवतः, द्रक्ष्यामः। इदानीं तु अन्तिमं रूपं किमस्ति इत्यस्य एव विषये चर्चा भवतु। अत्र पक्षद्वयं। प्रथमे पक्षे किं? विसर्गः यथा पूर्वं। द्वितीये पक्षे विसर्गस्य शकार। यदि अनन्तरं शकार अस्ति चेत् तथैव द्वितीय उदाहरणे प्रथम पक्षे कोऽपि परिवर्तनं न भवति। द्वितीय पक्षे विसर्गस्य शकार परिवर्तनं भवति। कस्मात् कारणात्? तस्मात् कारणात् विसर्गस्य शकार शकार एव परिवर्तनं भवति। उत्तमम्। अत्र अन्तिमे उदाहरणे किम्?
अन्तिमे उदाहरणे तथैव प्रथमपक्षे कोऽपि परिवर्तनं न भवति, द्वितीयपक्षे विसर्गस्य सकारपरिवर्तनं भवति। उत्तमं। तर्हि यथा पूर्वम् उक्तवान् महोदय, तस्य विषये एकवारं चिन्तनं कुर्मः। यदि अत्र द्वितीयपक्षे प्रथमं सकारः अस्ति इति चिन्तयतु, तस्य केन सूत्रेण शकारः भवति? शचुत्वं सूत्र आमाम् उत्तमं। तर्हि यथा भवान् उक्तवान् तथैव चिन्तयामः, तत्र न कोऽपि दोषः। द्वितीयपक्षे सकारः, तस्य अनन्तरं शकारस्य प्रभावेन स्तोः श्चुनाश्चुः, सकारः तु स्तुः मध्ये, शकारः श्चुः मध्ये, तर्हि श्चुना प्रभावेन सकारस्य शकारः। उत्तमं। तथैव अत्र किम्? द्वितीय उदाहरणे प्रथमं सकारः, तस्य किम्? तदनन्तरं ष्टुना स्टुनाष्टुः इत्यनेन सकारस्य शकारः भवति। उत्तमं। तृतीय उदाहरणे सकारः आगच्छति आरम्भे, तस्य किमपि परिवर्तनं न भवति। अत्र अन्यत् किमपि निमित्तं नास्ति। उत्तमं। तर्हि अत्र प्रथमे स्तम्भे सर्वत्र किम् अभवत्? आरम्भे विसर्गस्य स्थाने सकारः इति दृश्यते। तदनन्तरं अनन्तरं यः कोऽपि वर्णः अस्ति तस्य प्रभावेण सकारस्य अन्यत् किमपि परिवर्तनं भवति इत्येव विषयः। एतद् वयं जानीमः। एतेषां विषये इदानीं सूत्राणि द्रक्ष्यामः। एतस्य विषये कोऽपि प्रश्नः? महोदय, जिह्वामूलीयः वा उपध्मानीयः लेखनसमये किमपि अस्ति वा? अस्ति। लेखनसमये किं भवति, यथा अत्र विसर्गः कथं लिखामः वयम्? अत्र बिन्दुद्वयमस्ति। उपरि एकः बिन्दुः, तस्य अधोभागे अन्यः बिन्दुः। तत्तु स्पष्टं? न, अहं हस्तलेखनविषयं न वदामि। टैप् यदा तत् आमां, तत् न दृश्यते, मयापि न प्राप्तं कुत्रापि कथं वा तस्य लेखनम् इति। आमां, हस्तलेखने किं भवति, अत्र उपरि तत् जानामि। आमाम्, उत्तमम्। अस्तु अस्तु, सः एव प्रश्नः वा? टङ्कणविषये न जानामि अहमपि, प्रायः न दृश्यते सुलभतया कुत्रापि। अस्तु, अन्यः प्रश्नः नास्ति चेत् अत्र एतस्य अपि एकवारं पुनरावलोकनं कुर्मः। अत्र किं भवति द्वितीयस्तम्भे? शैलजा महोदय वदतु। वेङ्कटरामन् वदतु महोदय। रेफादेशः भवति यदि परे स्वराः वा मृदुव्यञ्जनानि वा सन्ति तर्हि विसर्गस्य स्थाने रेफः आदेशः। उत्तमं। विसर्गात् परं यदि स्वराः मृदुव्यञ्जनानि, एतेषु कोऽपि वर्णः, विसर्गात् पूर्वं किम्? ह्रस्व दीर्घ अकारः अस्ति चेत् उपध्मानीयः। ह्रस्व दीर्घ विहाय अन्य स्वराः भवति। उत्तमं। तौ वर्णौ वर्जयित्वा, तौ स्वरौ वर्जयित्वा अन्ये स्वराः भवन्ति विसर्गात् पूर्वं। विसर्गात् परं मृदुव्यञ्जनानि वा कोऽपि स्वराः भवति, केऽपि स्वराः भवन्ति, तर्हि विसर्गस्य स्थाने रेफादेशः भवति। उत्तमम्। अत्र विसर्गात् अनन्तरं यदि स्वराः मृदुव्यञ्जनानि नास्ति चेत् किं भवितुम् अर्हति? कर्कषव्यञ्जनानि भवति चेत् यथा पूर्वम् उक्तं तादृशं सन्धि भवति। उत्तमम् उत्तमं। यदि स्वराः मृदुव्यञ्जनानि नास्ति चेत् खर् एव अवशिष्यते। खर् अस्ति चेत् एतादृशं कार्यं यथा पूर्वं दत्तमस्ति। माहेश्वरसूत्रेषु यदि सर्वेषां वर्णानां गणना भवति चेत् कः प्रत्याहारः? अल् इति। उत्तमं। तेषु स्वर मृदुव्यञ्जनानां परिगणना कुत्र? अश् मध्ये। तर्हि अवशिष्टाः के?
खर् एव कल् वा कर् वा खर् इत्येव चिन्तयतु अस्माकं सौकर्यार्थं। तर्हि अश् योगः खर् इत्यत्र सर्वे वर्णाः अन्तर्भूताः। स्पष्टम्? अश् आम्। इत्युक्ते किम्? अच् स्वराः, हश् प्लस् हश् मृदुव्यञ्जनानि। उत्तमम्। अच् इति स्वराः, हश् इति मृदुव्यञ्जनानि आहत्य अत्र अश् इति चिन्तयितुं शक्नुमः। अश् अश् अस्ति चेत् एतादृशं कार्यम्। यदि अश् नास्ति चेत् किं भवितुम् अर्हति? खर्। खर् अस्ति चेत् तु किं कार्यमिति अस्माभिः इदानीमेव दृष्टम् अस्ति। स्पष्टम्? कस्यचित् कोऽपि प्रश्नः एतस्य विषये? नास्ति चेत् सूत्राणि द्रक्ष्यामः। महोदय, वर्गीयव्यञ्जनेषु अपि ऊष्माणः इति वक्तुं शक्नोति वा? अन्तस्थः वर्गीयव्यञ्जनेषु ऊष्माणः अवर्गीयव्यञ्जनानि एव इति न, वर्गीयव्यञ्जनेषु अपि सन्ति वा? नास्ति नास्ति, वर्गीयव्यञ्जनेषु नास्ति ते। व्यञ्जनानि इत्युक्ते कवर्ग ख वर्ग छ तेषु अपि नास्ति। ऊष्माणः अन्तस्थः वर्गीयव्यञ्जनेषु नास्ति, न सन्ति। वर्गीयव्यञ्जनानि 25, तथैव 4 ऊष्माणः, 4 अन्तस्थाः आहत्य 33 व्यञ्जनानि। स्पष्टम्? तत्र कोऽपि प्रश्नः वा भवत्याः? आम्, अहं चिन्तितवती तेषु किञ्चित् ऊष्माणः भवति इति। न न न नास्ति तथा। अस्तु, अन्यः प्रश्नः? नास्ति चेत् अत्र सूत्राणि कानि इति द्रक्ष्यामः। अत्र अहं किञ्चित् एकां पत्रिकां स्थापितवान् अत्रैव। कुत्र गतः? अत्र अस्ति। दृश्यते वा अत्र? अत्र कश्चन भिन्नः विषयः अपि अस्ति। अत्र केचन क्लेशाः भवितुम् अर्हन्ति। तस्मात् कारणात् एव विसर्गसन्धिविषये सूत्राणि वयं पूर्वं न पठितानि। कः वा क्लेशः इति चिन्तयामः चेत् किं भवति? अत्र उदाहरणं द्रक्ष्यामः। अत्र एतत् विण्डोस् अस्ति। आम्, रामः तिष्ठति इति उदाहरणम्। अत्र एकवारं फाण्ट् सैज़् अपि दृश्यते खलु? विसर्गसन्धिविषये किम् अस्ति? प्रक्रिया भिन्ना अस्ति। भिन्ना प्रक्रिया का अस्ति इत्युक्ते विसर्गं दृष्ट्वा अत्र तस्य कार्यं किं, विसर्गस्य स्थाने किम् इति चिन्तनं मा भवतु। पुनरेकवारं वदामि। प्रायः अस्माभिः किं दृष्टमस्ति पूर्वं? यत्र कुत्रापि सन्धिः भवति, द्वयोः वर्णयोः संहितायां किमपि कार्यं भवति। कस्यचित् वर्णस्य स्थाने किमपि अन्यत् किमपि आगच्छति, नो चेत् लोपः भवति। किन्तु उदाहरणार्थं यदि अपि अत्र कयोः मेलनं भवति? वदतु, कोऽपि वदतु। यद् अस्ति, अनन्तरम् इकारः अस्ति। वदतु। अत्र अकारः अस्ति, पि अस्ति। एतयोः मेलनं भवति। एतदेव विषयः। एतयोः मेलनावसरे परिवर्तनं किं भवति? इकारस्य स्थाने यकारः। उत्तमं। यण् सन्धिं भूत्वा इकारस्य स्थाने यकारः आगच्छति। यद् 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 दकारः यकारः अकारः मिलित्वा यद्यपि इति भवति। तर्हि अत्र किम् अभवत्? प्रथमपदस्य अन्ते इकारः, द्वितीयपदस्य आरम्भे अकारः, तयोः मेलनावसरे किञ्चित् कार्यं जातम्। एतत् तु स्पष्टमस्ति। विसर्गसन्धिविषये तादृशं चिन्तनं दोषाय। अत्र
पदस्य अन्ते विसर्गः अनन्तरं तिष्ठति। अत्र विसर्गतकारयोः मेलनेन किम् एतादृशं चिन्तनं मास्तु इति प्रथमविषयः। तत्र कथं वा चिन्तनीयम् अस्माभिः इत्युक्ते रामः पदं कथम् आगतं? तत्र रामः पदस्य मूलरूपमस्ति रामस् इति। कथं वा रामस् इति? एतस्य पठनम् अस्माभिः न कृतं, किन्तु प्रायः वयं सुप्रत्ययाः इति पूर्वमपि दृष्टवन्तः। तत्र विस्तारेण न पठितवन्तः, किन्तु सुप् इति प्रत्ययाः सन्ति इति तु अस्माकं ज्ञानमस्ति एव। तस्य विषये कोऽपि यथा रामः, राम इति प्रातिपदिकम् अस्ति, तस्य रूपाणि कानि वदतु एकवारं। राम, रामः, रामः रामौ रामाः उत्तमं, राम, रामाः, एतादृशानि रूपाणि भवन्ति। तत्र के वा प्रत्ययाः, के प्रत्ययाः सन्ति तत्र? सुप्रत्ययः। सुप्रत्ययः। तत्र कस्मात् कारणात् तस्य प्रत्याहारस्य नाम सुप् इति कोऽपि जानाति वा? सुप् न प्रथमविभक्ति एकवचने आरम्भे सु भवति, सप्तमी बहुवचने अन्ते इप् भवति। उत्तमं। तत्र सु औस् जस् इति प्रत्ययाः सन्ति। तत्र अन्तिमम् अस्ति किमपि यस्य अन्ते पकारः अस्ति। सुप् इत्येव अस्ति, तत्र कोऽपि क्लेशः भवेत्। अन्तिमस्य प्रत्ययस्य अन्तिमवर्णः पकारः। स्पष्टम्? अत्र आहत्य कति प्रत्ययाः? 21। युवि महोदय चिन्तयतु, आहत्य कति प्रत्ययाः अत्र? 21। उत्तमम्। 21। तर्हि तत्र प्रथमप्रत्यये हलो किम् अभवत्? क्षम्यतां, श्रूयते वा? आम्। तर्हि प्रथमप्रत्ययस्य आरम्भे किं? सु अस्ति। अन्तिमप्रत्ययस्य अन्तिमवर्णः प। तस्मात् कारणात् प्रत्याहारः भवति सुप् इति। स्पष्टम्? तर्हि अत्र सु इति प्रथमप्रत्ययः, तत्र उकारः अनुनासिक उकारः। स्पष्टम्? अत्र यः उकारः, सः उकारः अनुनासिक उकारः। अनुनासिकत्वं स्वराणाम् एव, व्यञ्जनानाम् अनुनासिकत्वं नास्ति इति वयं जानीमः। अनुनासिकभेदाः केवलं स्वराणाम् एव, न तु व्यञ्जनानाम्। तर्हि अत्र आमामां तत्रापि अस्ति। उत्तमं। व्यञ्जनेषु व्यञ्जनत्रयम् अस्ति, तत्रापि अनुनासिकत्वम् अस्ति। उत्तमं। सामान्यतया अनुनासिकत्वं स्वराणां विषये एव। स्पष्टम्? तर्हि अत्र सु इत्यत्र उकारः अनुनासिक उकारः, तर्हि किं भवति अत्र? अजनुनासिक। उपदेशे जनुनासिक इत्। उत्तमम्। उपदेशे अच् अनुनासिकः, तस्य इत् संज्ञा। तर्हि अस्मिन् प्रत्यये अनुनासिक उकारः, तस्य इत् संज्ञां भूत्वा किम् अवशिष्यते? सकार एव। अत्र किं भवति? सकारः। तस्मात् अनन्तरं एतयोः मेलनेन सु इति प्रत्ययः, तत्र उकारस्य इत् संज्ञा भवति। उपदेशे जनुनासिक इत् इत्यनेन तस्य लोपः भूत्वा अवशिष्यते किं? सकार एव। स्पष्टम्?
तर्हि अत्र यद्यपि वयं रामः इति लिखामः तस्य प्रथमे रूपं किमस्ति रामस् इति अस्ति एतत् स्पष्टं तस्य किञ्चित् कार्यं भूत्वा रामः इति उत्पद्यते तथैव द्विवचने किं भवति प्रथमा विभक्तौ औस् अनन्तरं जस् राम जस् मेलनेन रामाः सो औस् इत्येव अस्ति प्रायः तथैव राम औस् इत्येन औ अस्ति वा औट् अस्ति वा उत्तमम् औट् इति वा तर्हि राम प्रातिपदिकम् औट् प्रत्ययः तयोः मेलेन रामौ इति उत्पद्यते राम प्रातिपदिकं जस् प्रत्ययः तयोः मेलनेन रामाः तर्हि एकवचने किं राम प्रातिपदिकं सु इति प्रत्ययः तत्र रामस् इति उत्पद्यते तस्य अनन्तरं रामः भवति एतावत् स्पष्टं न कोऽपि क्लेशः तत्र कोऽपि वदतु बहुवचने कथं जकारस्य लोपः आम् तस्य विषये अस्माभिः पठनं न अभवत् एतावत् पर्यन्तं सुप्रक्रियायां जस् इत्यस्य कथं वा विसर्गः भवति राम इत्यस्य रामा भवति इत्यस्य विषये अस्माभिः न पठितमस्ति सः विषयः भिन्नः किन्तु सु इत्यत्र सकारः आरम्भे रामस् भवति इत्येव विषयम् अस्माभिः अत्र विषयः अस्माभिः द्रष्टव्यः अत्र तस्य विषये कोऽपि प्रश्नः नास्ति वा जस् इत्यनेन अत्र का प्रक्रिया इति अनन्तरं द्रक्ष्यामः तर्हि एतेन स्पष्टं किं भवति यद्यपि अत्र रामः अस्ति तस्य मूलरूपं किमस्ति रामस् इति अत्र तस्य चिन्तनम् अस्माभिः कर्तव्यम् इति एकः विषयः प्रथमविषये किं यत्र कुत्रापि विसर्गः अस्ति तस्य पूर्वं किम् अस्ति इत्यस्य चिन्तनम् आवश्यकं विसर्गसन्धिविषये तर्हि अत्र रामस् तिष्ठति अस्ति चेत् इदानीं किम् इति प्रश्नः उदेति तस्य विषये सूत्राणि सन्ति कानि तानि सूत्राणि अत्र पश्यन्तु प्रथमं सूत्रमस्ति ससजुषोः रूः इति प्रथमं सूत्रं संख्या अपि अत्र दत्ता अस्ति अष्टमोऽध्याये द्वितीये पादे षष्ठितम सूत्रम् तर्हि ससजुषोः रूः अत्र किं पदस्य इत्यस्य अधिकारः अनुवृत्तिसहितसूत्रं किं ससजुषोः रूः पदस्य तर्हि पदस्य इत्यस्य अधिकारः अनुवृत्तिसहितसूत्रं ससजुषोः रूः पदस्य ससजुषोः इत्युक्ते किम् अत्र पदद्वयमस्ति सकारः सजुष् इति अन्यत् एकं पदमस्ति शब्दः अस्ति सजुष् षष्ठीविभक्त्यन्तं पदम् इति एतत्तु वयं एतस्य ऊहां कर्तुं शक्नुमः ससजुषोः इति किं रूपं षष्ठ्यन्तं द्विवचनम् एतत् वक्तुं शक्नुमः तर्हि अत्र किं भवति एकं पदमस्ति सः षष्ठ्यन्तं तथैव सजुषः किं भवति रुः भवति इति प्रथमाविभक्तिरूपं पदस्य इत्यस्य अधिकारः एतावत्पर्यन्तं स्पष्टं सः इति किं रूपं षष्ठ्यन्तं कस्य षष्ठ्यन्तं तस्य प्रथमाविभक्तिरूपं किं यदि एतत् षष्ठ्यन्तम् अस्ति चेत् तस्य प्रथमाविभक्ति एकवचनरूपं किं स इत्येव उत्तमं स इत्यस्य सः यथा भवान् मरुतः उत्तमं हलन्तपदं सः सजुष् सजुषः तयोः स्थाने रुः आदेशः प्रथमाविभक्ति किं सूचयति पाणिनिसूत्रे आदेशः एकः अर्थः आदेशः इति तर्हि किम् एतेन अर्थः कः
सकारस्य किं भवति? सजुष इति कश्चन शब्दः तत्रापि किञ्चित् कार्यं भवति, सः विषयः भिन्नः। यथा अस्माभिः पूर्वमपि दृष्टमस्ति पदान्तात् टोरणाम् इति, स्मरन्ति वा? अनाम् इति अस्ति, तथैव अत्रापि कश्चन अपवादः अस्ति, तस्य विषये महर्षि पाणिनिना अत्र सजुष इत्यस्य शब्दस्य अपि अत्र उल्लेखः कृतः अस्ति। तस्य विषये चिन्ता मास्तु। मुख्यविषयः कः अत्र? सः स्थाने रुः आदेशः इत्येव अस्माभिः अवधेयम्। किं भवति अत्र? सः स्थाने रुः आदेशः। अत्र सः इति षष्ठ्यन्तं रूपं, रुः इति प्रथमान्तं, तस्मात् कारणात् सः स्थाने रुः आदेशः इति सूत्रस्य अर्थः। स्पष्टम्? एतावत्पर्यन्तं? तर्हि सः स्थाने एतेन किं? येन विधिस्तदन्तस्य इत्युक्ते किं? यत्र एतस्य चिन्ता मास्तु इदानीं। तर्हि एतस्य कः अर्थः इत्युक्ते, यथा वयम् अत्र दृष्टमस्ति अस्माभिः, अन्तिमे अत्र एतत् उदाहरणं द्रक्ष्यामः। बालः तत्र, नो चेत् बालस्तिष्ठति, अत्रैव पश्यतु। अत्र अन्तिमे किमस्ति? सकारः अस्ति। तस्य स्थाने रुः आदेशः इति एतस्य अर्थः। एतस्य सूत्रस्य कः अर्थः? सकारस्य स्थाने रुः इति आदेशः। रुः इत्युक्ते किं? तत्र रुः इत्यनेन केवलं रकार एव सूचितः अस्ति इत्येव चिन्तयतु। इदानीं किमर्थं तस्य रुः इति संज्ञा जाता इति भिन्नः विषयः। तर्हि अस्माकं कृते रुः इत्यनेन रकारः एव अवगन्तव्यः इत्येव चिन्तयतु इदानीम्। अनन्तरं रुप्रकरणम् इति अस्ति, तस्य कदाचित् चर्चां भवेत्। किन्तु इदानीं रुः इत्युक्ते किं? रेफः, रकारः, र इत्येव। तर्हि किं भवति एतेन? सूत्रस्य अर्थः कः? सकारस्य स्थाने रकारः। यदि सुलभतया लिखामः एतस्य सूत्रस्य अर्थः, तर्हि किम्? अस्माकं कृते सजुष इति शब्दस्य तु काचित् चिन्ता अस्माभिः आवश्यकी नास्ति। सकारस्य एव मुख्यविषयः। तर्हि आहत्य अस्माकं कृते सौकर्यार्थं सुलभतया लिखामः, किञ्चित् सुलभतया लेखनं भवेत् चेत् कथं भवितुमर्हति? सकारस्य स्थाने रकारः, रेफः। रकारः, रेफः, तत्र तु कोऽपि भेदः नास्ति, एतत् तु स्पष्टं भवेत्। सकारस्य स्थाने रेफः इत्येव तात्पर्यम्। अस्माकं कृते तात्पर्यं किम् एतस्य सूत्रस्य? सकारस्य स्थाने रेफः इति यदि वयं जानीमः चेत् अत्र का प्रक्रिया भवति? रामर् तिष्ठति। स्पष्टम्? एतावत्पर्यन्तं? ससजुषो रुः इति सूत्रेण अत्र सूत्रं किं? ससजुषोः क्षम्यतां, रुः इति एतेन सूत्रेण सकारस्य स्थाने रकारादेशः भूत्वा रामर् तिष्ठति इति आगच्छति। एतावत्पर्यन्तं स्पष्टं? सूत्रस्य अवगमनं भवतु। तत्र सूत्रेषु अन्यत् किमपि अस्ति तस्य किम् इत्यस्य चिन्ता मास्तु। इदानीमेव ससजुषो रुः इत्यत्र सजुष इति शब्दः अस्ति, तस्य चिन्ता मास्तु। सः इति षष्ठ्यन्तं, रुः इति प्रथमान्तं, रुः इत्यनेन केवलं रकारः इत्येव सूचितः। सः इति षष्ठ्यन्तं किं सूचयति? तस्य स्थाने। तर्हि आहत्य एतस्य सूत्रस्य तात्पर्यं किमस्ति? सकारस्य स्थाने रेफादेशः इति स्पष्टमस्ति चेत् अत्र कार्यं किं भवति? सकारस्य स्थाने रकारः आगतः। रामस्तिष्ठति इत्यत्र रामर् तिष्ठति इति प्रथमसोपानस्य फलम्। स्पष्टम्? अग्रे सरेम? अग्रिमे किं भवति इति अन्यत् सूत्रम्। एतत् सूत्रमस्ति खरवसानयोर्विसर्जनीयः
खरवसानयोर्विसर्जनीयः इति सूत्रम्। अष्टाध्याये एव एतत् सूत्रमस्ति तृतीये पादे। तर्हि अत्र किमस्ति? खर् अवसानयोः, खरवसानयोः एतस्मिन् पदे पदद्वयम् इति चिन्तयितुं शक्नुमः, समस्तपदमेतत्। तर्हि किं किम् अस्ति अत्र? खर् इति प्रत्याहारः, तथैव अवसानम्। अवसानम् इत्युक्ते किं? विरामः, अवसानो विरामः इति अस्माभिः पठितमस्ति पूर्वं। तस्मात् अनन्तरं किमपि नास्ति इत्युक्ते अवसानम्। अन्तिमं पदम्, अन्तिमं वर्णः, अन्तिमवर्णः, तस्मादनन्तरं किमपि नास्ति चेत् तत्र किम्? अवसानं भवति। एतदपि वयं जानीमः। तर्हि अत्र खर् अवसानः, अवसानम्, आम् खर् अस्ति, अवसानम् अस्ति चेत् खरवसानयोः इति वक्तुं शक्नुमः। एतस्य का विभक्तिः? षष्ठी वा सप्तमी वा भवितुम् अर्हति, किन्तु श्लोके इत्यत्र खरवसानयोः इति सप्तम्यन्तम्। स्पष्टम्? एतस्मिन् श्लोके सूत्रे खरवसानयोः इत्यस्य पदस्य सप्तमी विभक्तिः। तर्हि किं जातमत्र? खरवसानयोः विसर्जनीयः इति दत्तमस्ति। विसर्जनीयः इत्यस्य कः अर्थः? विसर्गः एव। विसर्जनीयः इत्यस्य विसर्गः इत्येव अर्थः, अन्यत् किमपि नास्ति तत्र। तर्हि संहितायाम् इत्यस्य अधिकारः एतत् वयं जानीमः। पदस्य इत्यस्यपि अधिकारः अत्र दृश्यते। तर्हि अत्र किं भवति? रः इत्यस्य अनुवृत्तिः अस्ति। अनुवृत्तिः कस्य अत्र? रः इत्यस्य अनुवृत्तिः। तेन किं जातं? रः विसर्जनीयः खरवसानयोः इत्यस्य अत्र प्रामुख्येन चिन्तनं भवतु। एकनिमिषम्। त्रयाणां पदानां चिन्तनं भवतु अत्र। किमर्थं न लिखति? अस्तु। रः इत्यस्य का विभक्तिः? कोऽपि वदतु? स्मिता महोदय प्रयत्नं करोतु। षष्ठी। षष्ठ्यन्तं। विसर्जनीयः इत्यस्य? प्रथमा। उत्तमं। खरवसानयोः इत्यस्य? सप्तमी। उत्तमं। तर्हि आहत्य सूत्रे विभक्तीनां कः अर्थः इति वयं जानीमः एव। तर्हि एतस्य कः अर्थः? रकारस्य स्थाने विसर्गः आदेशः भवति परे खर् अस्ति चेत्। उत्तमम्। अवसानमस्ति चेत्, खर् अस्ति चेत् किं भवति? स्थाने विसर्गः भवति। उत्तमं। तावदेव एतस्य अर्थः। यदि सुलभतया लिखामः चेत् यथा भवती उक्तवती तथैव रकारस्य स्थाने विसर्गः खरि अवसाने च। महोदय, यदा अवसानं भवति तर्हि संहितायाम् इति कथं भवेत्? संहितायाम् इत्यस्य अधिकारः अस्ति, तस्मात् कारणात्। न, अवसानम् अस्ति चेत् संहिता न भवति किल? तत्तु सत्यं। तत्र संहितायां यथा वयं प्रायः जानीमः संहिता इत्युक्ते किं, तया दृष्ट्या तु संहिता नास्ति, किन्तु प्रायः अत्र संहितायाम् इत्यस्य अधिकारः अस्ति, तस्मात् कारणात् कार्यं भवति। यदा परिवर्तनं भवति तदा सन्धि अथवा संहिता एवं वक्तुं शक्नोमि? आम् आम्, सूत्रस्य प्रसक्तिः भवति, तस्मादनन्तरं कार्यं भवति। किन्तु शैलजा महोदयायाः प्रश्नः अस्ति, अवसानम् अस्ति चेत् तस्मिन् प्रसङ्गे संहितायाम् इति कथं वा वक्तुं शक्नुमः? खरः अपि अस्ति किल? तत्तु भिन्नः प्रसङ्गः। खर अवसानम् एकयोः स्थाने एव न भवति खलु। खर् भवेत् नो चेत् अवसानं भवेत्। अनन्तरं यस्मिन् पक्षे अवसानमेव अस्ति
तस्मिन् पक्षे संहिता इति वक्तुं शक्नुमः वा इति तस्याः प्रश्नः। उत्तमः प्रश्नः। तर्हि अत्र अवसाने अपि सूत्रे दत्तमस्ति, तस्मात् कारणात् कार्यं भवति इत्येव चिन्तयतु। संहितायाम् इत्यनेन न, किन्तु अवसानम् अपि अत्र उल्लिखितमस्ति, तस्मात् कारणात् सूत्रस्य प्रसक्तिः अस्ति इति ज्ञात्वा अग्रे सरेम। प्रश्नः तु उत्तमः। पूर्वे अपि वयं पठित आमां वा अवसाने इट्स् लाइक तत्रापि आल्सो संहितायाम् इवन दो इट्स एट द एंड। सत्यं सत्यं। तर्हि अवसानप्रसङ्गे अपि एतादृशं कार्यं भवति इति तस्य अर्थः। उत्तमं, तावदेव। अस्तु, तर्हि अत्र right, because there is a change, therefore it's a sandhi even if it is avsane. सत्यं सत्यं। तर्हि यदि सोपानेन चिन्तनं भवेत् चेत् किम्, आरम्भे तु सूत्रस्य प्रसक्तिः, सूत्रे अवसाने इति उक्तमस्ति, तस्मात् कारणात् सूत्रस्य प्रसक्तिः भवति, तस्मात् कारणात् सूत्रेण यत् कार्यं विहितमस्ति तत् कार्यं भवति इति चिन्तनम्। यथा भवान् उक्तवान् तदपि सत्यं। प्रश्नः अपि उत्तमः। अग्रे सरेम। तर्हि सूत्रस्य अर्थः किम्? रकारस्य स्थाने विसर्गः, खरि अवसाने च। खर् प्रत्याहारे कश्चन वर्णः अस्ति चेत् इति खरि इत्यस्य अर्थः। सामान्यतया खरि इति न लिखितव्यम् अत्र, किन्तु समयस्य अभावात् तत्र खरि इत्येव अहं लिखितवान्। स्पष्टं वा? सूत्रस्य अर्थः स्पष्टमस्ति चेत् अत्र कार्यं कीदृशं भवति? अत्र एतत् सूत्रं यदि अहं स्थापयामि, किं सूत्रमस्ति? खरवसानयोर् विसर्जनीयः इति सूत्रम्। तेन किं भवति कार्यं? रः स्थाने, रकारस्य स्थाने किं? विसर्गः। तर्हि आहत्य किं जातम् अत्र? रामः तिष्ठति इत्येव जातम्। इदानीं किम् इति प्रश्नः। तर्हि अत्र अन्यत् सूत्रमस्ति, विसर्जनीयस्य सः। विसर्जनीयस्य सः सूत्रं किं वदति? एतस्य चिन्ता मास्तु, इदानीमेव अत्रैव पश्यन्तु। विसर्जनीयः इत्युक्ते किं? विसर्गः एव। तस्य षष्ठी विभक्तिः अस्ति अत्र। एतत् पदं षष्ट्यन्तम्, एतत्तु स्पष्टमेव अस्ति। तर्हि एतस्य कः अर्थः? विसर्गस्य स्थाने सकारः। कदा? खरि इत्यस्य अनुवृत्तिः, संहितायाम् इत्यस्य अधिकारः। तर्हि अर्थः कः एतस्य? विसर्गस्य स्थाने सकारः भवति। कदा? खरि परे। स्पष्टं? यत्र विसर्गः अस्ति सः विसर्गः मूलतः नास्ति, आरम्भे किमपि अस्ति, तस्य स्थाने रकारः आगतः, रकारस्य स्थाने विसर्गः आगतः, तस्य विसर्गस्य अनन्तरं खर् वर्णः अस्ति चेत् सकारः भवति इति विषयः। तर्हि अत्र किं भवति? एतेन सूत्रेण विसर्जनीयस्य सः लिखामि, चिन्ता मास्तु। अत्र विसर्जनीयस्य सः। विसर्गसन्धिविषये कार्यं तु सुलभमेव अस्ति, कार्यस्य विषये भ्रमः नास्ति, किन्तु सूत्राणां विषये भ्रमः भवितुम् अर्हति। तस्मात् कारणात् एव एतस्य पठनम् इदानीं भवति। एकवारं स्पष्टमस्ति चेत् तत्रापि कोऽपि न क्लेशः। तस्मात् कारणात् एव अहं शनैः उक्तमस्मि, वदन् अस्मि अत्र। तर्हि अत्र किं? विसर्जनीयस्य सः, विसर्गस्य स्थाने सकारः खर् वर्णः अनन्तरम् अस्ति चेत्, अनुवृत्तिसहितसूत्रे किम् अस्ति? खरि इति अस्ति। तर्हि एतस्य सूत्रस्य अत्र प्रसक्तिः अस्ति वा नास्ति इति द्रक्ष्यामः। अत्र विसर्गः अस्ति, विसर्जनीयस्य, तकारः खर् प्रत्याहारे अन्तर्भूतः। तर्हि अत्र सूत्रस्य प्रसक्तिः। सूत्रेण कार्यं किं विहितं? विसर्गस्य स्थाने सकारः। अत्र सः इति प्रथमाविभक्त्यन्तं रूपम् आदेशरूपेण एव दत्तमस्ति। तत्र कार्यं किं? विसर्गस्य स्थाने सकारः। तर्हि
किं भवति अत्र सन्धि अवसरे रामस् तिष्ठति। इदानीं किमपि कार्यं नास्ति, केवलं वर्णमेलनमेव। आहत्य अत्र किं भवति? रामस् तिष्ठति। एतत् प्रायः अस्माभिः पूर्वं किं पठितमस्ति? रामः तिष्ठति अस्ति चेत् विसर्गस्य स्थाने सकारः। अत्र नोपि अन्यत् किमपि कार्यं भवितुं नार्हति, कस्यापि सूत्रस्य प्रसक्तिः नास्ति। एतत् प्रथमं सोपानम्। एतत् प्रश्नः दत्तमस्ति चेत् अस्माकम् उत्तरं किमस्ति? विसर्गस्य स्थाने सकारः। किन्तु तत्र सूत्राणि यदि द्रक्ष्यामः चेत् एतादृशी प्रक्रिया। एतत् प्रथमं सोपानं नास्ति। प्रथमं सोपानम् इत्यत्र आरभ्य रामस् इति प्रथमं रूपम् अस्ति इति चिन्तयित्वा अग्रे तस्य सकारस्य, एषः सकारः कुतः आगतः? एषः सु इति प्रत्ययः अस्ति मूले। सुप्रत्याहारस्य प्रथमः प्रत्ययः सु। तत्र उकारस्य यत् संज्ञां भूत्वा अवशिष्टः यः सकारः सः अत्र दृश्यते। एतत् प्रथमं सोपानम्। तदनन्तरम् अग्रे सरेम चेत् सकारस्य स्थाने रेफः, ससुजुषोरुः, रकारस्य स्थाने विसर्गः, खरवसानयोः विसर्जनीयः। खर अवसानयोः अत्र खर अस्ति, तस्मात् कारणात् अत्र विसर्गस्य स्थाने खरिपरे सकारः। तदनन्तरं न किमपि निमित्तं न किमपि कार्यं, केवलं वर्णमेलनं, रामस् तिष्ठति इति एकवारं स्पष्टमस्ति चेत् बहुत्र कोऽपि भ्रमः नास्ति। एतावत्पर्यन्तं स्पष्टमस्ति वा? भ्रमः अस्ति वा? पठनमेव आवश्यकं। किं चिन्तयन्ति सर्वे? सन्ति वा सर्वे? आम् आम् उत्तमम्। प्रश्नाः न सन्ति, किन्तु जनाः सन्ति वा न इति प्रश्नः। अस्तु, तर्हि अत्र यथा वयं पूर्वम् उक्तवान्, विसर्गसन्धिविषये कार्यं किम् इत्यस्य विषये सौलभ्यमेव अस्ति, तत्र कोऽपि क्लेशः नास्ति। सूत्राणां विषये एव भ्रमः भवितुम् अर्हति। किन्तु यदा वयं जानीमः विसर्गसन्धिविषये, वाक्ये लौकिके यत्र विसर्गः अस्ति तस्मात् आरभ्य एव अग्रे प्रक्रिया न भवति, किन्तु पूर्वं तस्य रूपं किम् अस्ति तत् चिन्तयित्वा अस्माभिः सूत्राणि तत्र प्रयुक्तव्यानि इत्येव प्रथमः क्लेशः। तद् यदि वयं सम्यक्तया जानीमः चेत् तदनन्तरम् एतानि सूत्राणि सन्ति, तस्य एकवारं सम्यक्तया पठनं भवति चेत् न तत्र कोऽपि भ्रमः। तर्हि पुनरेकवारं अनुस्वारसन्धि यदा वयं पठितम् आसीत्, तस्मिन् समये अपि भवान् येन विधिः तदन्तस्य लोन्तस्य इति तत् सूत्रद्वयं दृष्टवन्तः। तदेव अत्र अपि तदेव किल? तावदेव। एतस्य अन्यत् किमपि आम्, एते परिभाषासूत्रे, आम्, एते परिभाषासूत्रे तयोः कार्यं बहुत्र दृश्यते। अस्तु, एतयोः कार्यं किम् अस्ति इत्युक्ते, यत्र कुत्रापि अत्र पश्यन्तु, सः स्थाने रुः आदेशः, सः स्थाने रुः आदेशः इति सत्यं स्पष्टमस्ति अत्र। किन्तु एतस्य सूत्रस्य कः अर्थः? यत्र कुत्र यदि स इत्येव दृश्यते चेत् तस्य स्थाने एव रुः आदेशः इति अस्माभिः यदि अवगन्तव्यम्, अस्माकं ज्ञानं भवति चेत् तस्य अत्र प्रसक्तिः भवितुम् अर्हति वा? अत्र स अस्ति वा? आम्, अस्ति। किन्तु केवलं सकार एव अस्ति वा अत्र?
अत्र सकार दृश्यते किन्तु केवलं सकार अस्ति वा? नास्ति। अत्र रामस् इति पदमस्ति, तस्य पदस्य अन्ते सकारः अस्ति। आम्। स्पष्टम्? हम्म। अत्र केवलं सकारः पदस्य नास्ति, अन्ते। पदस्य अन्ते सकारः अस्ति। आम्। किन्तु सूत्रं किं वदति? सूत्रं वदति सकारस्य स्थाने रुः। तर्हि एतेन सूत्रेण किम् उक्तमस्ति? सकारस्य स्थाने रेफ इत्येव उक्तमस्ति। न तु रामः पदस्य अन्ते यः सकारः, रामस् पदस्य अन्ते तत्रत्य एतस्य सूत्रस्य प्रसक्तिः कथं वा वक्तुं शक्नुमः इति प्रश्नः उदेति। अत्र सूत्रे तु केवलं सकारस्य स्थाने रेफः इत्येव उक्तमस्ति। आम्, यदा प्रश्नः भवति हाँ, तदा तर्हि परिभाषासूत्रम्। एतत् परिभाषासूत्रम् आगत्य साहाय्यं करोति। आम्। एतत् सूत्रं किं वदति? येन विधिः तदन्तस्य, विधिः येन भवति तदन्तस्य। तर्हि अत्र विधिः केन भवति? सकारेण। आम्। तर्हि तदन्तस्य इत्युक्ते किं? तस्य पदस्य स्थाने। न न न न, तदन्तस्य। तदन्तस्य इत्युक्ते किं? पदस्य। पदस्य स्थाने रेफः इति एतेन सूत्रेण स्पष्टं भवति। आम्। न तु अन्तस्य सकारस्य, किन्तु सकारस्य न। पदस्य। हाँ, पदस्य। पदस्य। तदानीम् अन्यः प्रश्नः उदेति, पदस्य स्थाने एव कार्यं भवति वा? पदस्य अन्ते यः सकारः अस्ति तस्य स्थाने? अलोन्तस्य। अलन्तस्य आगत्य तत्र साहाय्यं करोति, न तु पदस्य स्थाने, किन्तु पदस्य अन्ते यः अल्वर्णः तस्य स्थाने। तर्हि आहत्य मिलित्वा किं भवति? पदस्य अन्ते यः सकारः तस्य स्थाने रेफः इत्येव। तत्र प्रामाणिकतया द्रक्ष्यामः केन सूत्रेण कार्यं भवति इति। प्रमाणं किम् इति दृष्ट्वा यदि वयं जानीमः चेत् तर्हि तत्र एतयोः परिभाषासूत्रयोः साहाय्यम् आवश्यकम्। यदि एतेन साहाय्यं भवति चेत् एव तस्य चिन्तां कुर्वन्तु, नो चेत् तस्य चिन्ता मास्तु। तर्हि एतयोः कार्यं किम् इति स्पष्टम्? अस्तु महोदय, एक प्रश्न उदेति। We start from one place, we end up at the same place. भवति, तथा भवति। After going through three sutram, we end up at the same place. Ramas tishtati. अत्र स्पष्टम्। महोदय, पदस्य इति पदस्य अनुवृत्तिः अस्ति वा नियमसूत्रस्य? एकनिमिषं महोदय, युबि महोदयस्य प्रश्नः कः? तस्य समाधानं। We start with Ramas tishtati. After all the parivartanam, we end up with Ramas tishtati also. So what is the अत्र कार्यं न दृष्टं, किन्तु यदि अन्यः उदाहरणमस्ति इति चिन्तयतु। रामस्तिष्ठति इत्यस्य स्थाने चलति इति चिन्तयतु। अत्र किं? ससजुषोरुः इत्यनेन सकारस्य स्थाने रकारः, एतेन रकारस्य स्थाने विसर्गः। अत्र स्थापयामि। अत्रापि प्रायः भवतः प्रश्नः यथा पूर्वमेव। एतावत्पर्यन्तम् आगत्य अत्र किं भवति? रामश्चलति इति भवति, चुनाशुः इति भूत्वा अत्र रामश्चलति। अत्रापि प्रायः चलति न चलति। भवतः प्रश्नः अत्रापि भवान् पृच्छेत् किमर्थम् अत्रैव आगतः इति खलु? रामश्चलति इत्यत्र। सत्यम्। अन्यत् उदाहरणं द्रक्ष्यामः। किम् इत्युक्ते
गच्छति न न न न न मतिः कविः चलति इति चिन्तयतु। कविः गच्छति गच्छति इति चिन्तयतु। कविः गच्छति, अत्र किं भवति? कविर् कविर्गच्छति मृदुव्यञ्जनम् अस्ति वेट् सोपानेन गच्छामः। एकनिमिषं। ससुजुषोरुः मृदुव्यञ्जनेन कारणेन इति तु अस्माभिः दृष्टं महोदय, तत्तु सत्यम्। अत्र सूत्राणां प्रयोजनं किं, सूत्राणां कार्यं किम् इत्यस्य विषये चर्चा खलु। यथा पूर्वम् अस्माभिः दृष्टं तत्तु ज्ञानं तु स्पष्टमस्ति, किन्तु केन सूत्रेण इत्यस्य चर्चा इदानीं। तस्मात् कारणात् एव शनैः गच्छामः। अत्र आरम्भे किं भवति? कवि अस्ति वा? अत्र नास्ति, कविस् इति अस्ति। कवि इति प्रातिपदिकं, सु इति प्रत्ययः मिलित्वा किं भवति? कविस् भवति। स्पष्टम् एतावत्पर्यन्तं? प्रथमं सोपाने। अत्र किं भवति तर्हि? ससुजुषोरुः इत्यनेन कविर् गच्छति गच्छति। अत्र किं भवति? खर्वसानयोर्विसर्जनीयः इत्यस्य प्रसक्तिः अस्ति वा? नास्ति। किमर्थं नास्ति? सत्यम्। अत्र लिखामि, कविः गच्छति इति अस्माकं उदाहरणं तत्र आरम्भे लिखामि। एतस्मिन् प्रसङ्गे किम् इति प्रश्नः भवति। गकार तु खर् नास्ति। खर् नास्ति, तर्हि एतस्य प्रसक्तिः नास्ति। तर्हि रकारस्य स्थाने विसर्गः नास्ति, विसर्गस्य स्थाने सकारः इत्यस्य किमपि कार्यं नास्ति। तर्हि अन्ततो गत्वा अत्र केवलं वर्णमेलनं। कविर्गच्छति। कविर्गच्छति। अत्र प्रक्रियायां विसर्गः कुत्रापि नास्ति एव। स्पष्टम्? अत्र प्रक्रियायां विसर्गः दृश्यते वा कुत्रापि? नास्ति एव। तथैव एतस्य सहायं, विसर्गस्य स्थाने रेफः गतवा। अत्र अस्माभिः पूर्वं किं पठितं? विसर्गात् पूर्वम् अकार आकारं विहाय अन्यत् किमपि वर्णः अच्वर्णः, तस्मादनन्तरं स्वराः मृदुव्यञ्जनानि सन्ति चेत् विसर्गस्य स्थाने रेफः इति अस्माभिः पठितम्। इदानीमेव पठितं खलु। अत्र पश्यन्तु किं लिखितमस्ति अत्र। विसर्गात् पूर्वम् अकार आकारौ विहाय अन्यः स्वरः, विसर्गात् परं स्वराः मृदुव्यञ्जनानि, तेषु कश्चन वर्णः। अस्मिन् प्रसङ्गे अत्र अस्माभिः किं पठितमस्ति? विसर्गस्य स्थाने रेफः इति पठितमस्ति। सूत्राणि किं वदन्ति? अत्र आरम्भे किम् अस्ति? सकारः अस्ति। अत्र किञ्चित् काचित् प्रक्रिया, तेन किम् अन्ते रेफः आगच्छति। तर्हि अत्र विसर्गस्य स्थाने रेफः इति कुत्रापि नास्ति। स्पष्टम्? तस्मात् कारणात् एव पूर्वं यत् रूपमस्ति तं दृष्ट्वा केषां सूत्राणां प्रसक्तिः इत्यस्य चिन्तनं भूत्वा एव कानि रूपाणि उत्पद्यन्ते तस्य चिन्तनम् आवश्यकम्। स्पष्टम्? अस्तु, तर्हि एतत् स्पष्टम् अस्ति चेत् अन्यस्य कश्चन प्रश्नः? शैलजा महोदय, भवत्याः प्रश्नः अस्ति वा इदानीं? भवती अपि मध्ये किमपि उक्तवती? पूर्व स्लैड् मध्ये महोदय। एतस्य विषये वा? न एतस्य न, अत्र एव। अस्तु अस्तु। पदस्य अस्य पदस्य अधिकारसूत्रे एव येन विधिस्ततन्तस्य अलोन्तस्य अपि सन्ति वा? न एते सूत्रे परिभाषासूत्रे प्रथमाध्याये एव आगच्छन्ति।
आम् आगच्छति। पदस्य इस्य अनुवृत्तिः अत्र न अस्ति वा? अत्र अस्ति इति मन्ये ससुचोरुः। न न अत्र परिभाषासूत्रे नास्ति सूत्रस्य नास्ति, मध्ये अत्र नास्ति। तर्हि कथं पदस्य इति वयं स्वीकर्तुं शक्नुमः? अत्र न उक्तमेव येन विधिस्तदन्तस्य अलोन्तस्य एव अस्ति, पदस्य हा, इति अनुवृत्तिः नास्ति। नास्ति नास्ति, सत्यम्। अत्र किं भवति, पदस्य इत्यस्य अनुवृत्तिः अत्र एव अधिकारः। यदि एतदेव सूत्रं पश्यामः चेत् कः अर्थः अत्र, सः पदस्य स्थाने रुः इति अर्थः उदेति। आम् तत्र प्रश्नः, तत्र भ्रमः अस्ति। तत्र सः आम् पदस्य एव वा अन्यस्य कस्यापि, तस्मिन् प्रसङ्गे परिभाषासूत्रम् आगत्य वदति तथा न केवलं सः पदस्य च तथैव अन्तस्यापि। स्पष्टम्? तर्हि परिभाषासूत्रम् अत्र पदस्य इति एव न किल, पदसंज्ञा नास्ति चेत् अपि कार्यं करोति वा? करोति। अत्र येन विधिः उक्तम् अस्ति तदन्तस्य अपि कार्यम् अत्र भवति इति। अत्र पदस्य अस्ति इत्यस्मात् कारणात् एतस्य सूत्रस्य प्रसक्तिः इति न। अतः अवगमनं कथं भवेत्, पदस्य अन्ते यः सकारः तस्य एव स्थाने इति कथं वक्तुं शक्नुमः? तस्य एव इति न, तस्यापि। अत्र सः पदस्य स्थाने रुः आदेशः, सकारस्य इति अहं लिखितवान् अत्र, तस्य कः अर्थः, सः पदस्य स्थाने। तर्हि कश्चन स इत्येव पदमस्ति इति चिन्तयतु कुत्रचित्। यदा एतत् पदमस्ति इति चिन्तयतु, स तिष्ठति इत्येव पदमस्ति चेत् तत्र एतस्य सूत्रस्य प्रसक्तिः इति स्पष्टम्। परन्तु तत्र एव एतस्य सूत्रस्य प्रसक्तिः वा इति न। इत्यत्र साहाय्यं कस्य भवति, एतयोः सूत्रयोः साहाय्यं भवति, न केवलं यः पदमेव नास्ति, कोऽपि अन्यः पदसंज्ञा नास्ति, कोऽपि अन्यः वर्णान् समूहः सन्ति, तेषाम् अन्ते सः अस्ति चेदपि एतादृशं भवति वा? भवति इति मन्ये। यत्र कुत्रचित् कस्यापि कार्यं भवति, कस्यचित् स्थाने किञ्चित् कार्यमस्ति, तर्हि तत् कार्यं न केवलं तस्य वर्णस्य स्थाने, किन्तु सः वर्णः यस्य कस्यापि पदस्य अन्ते आगच्छति तस्य पदस्य स्थाने च इति एतत् सूत्रं वदति। पदसंज्ञा आवश्यकं वा? नास्ति। एतस्य सूत्रस्य प्रसक्तिनिमित्तं पदसंज्ञा आवश्यकं नास्ति। आम् येन केनापि सूत्रेण कस्यचित् वर्णस्य स्थाने किञ्चित् कार्यम् उक्तमस्ति, षष्ठ्यन्तं तु आवश्यकमस्ति। आमाम् स्पष्टं, षष्ठ्यन्तम् आवश्यकमस्ति। प्रायः एतादृशं कार्यं पदस्य अधिकारे एव अस्ति इति मन्ये। स्पष्टं? तर्हि कस्यचित् वर्णस्य स्थाने किञ्चित् कार्यम् अस्ति केनचित् सूत्रेण, तस्मिन् प्रसङ्गे एतत् सूत्रं वदति न केवलं तस्य वर्णस्य स्थाने, किन्तु सः वर्णः यस्यापि पदस्य अन्ते भवति तस्य पदस्य अपि। तदनन्तरं प्रश्नः वदति पूर्णपदस्य स्थाने एव वा तस्य पदस्य अन्त्यस्य स्थाने इति। एतेन सूत्रेण तस्य भ्रमस्य निर्वहनं भवति, निर्मूलनं भवति, निराकरणं भवति, क्षम्यताम्। धन्यवादः। अस्तु, एतत् स्पष्टम् अस्ति चेत् कः समयः? तर्हि उदाहरणानि द्रक्ष्यामः। एतत् स्पष्टमस्ति चेत् सन्धिपुस्तकमस्ति वा? सन्धिपुस्तकं तत्र विसर्गसन्धिप्रकरणे पश्यन्तु एकवारं कानि उदाहरणानि सन्ति। व्यञ्जनसन्धिः अस्माभिः पठितानि च। विसर्गसन्धिः प्रायः पूर्वम् अस्ति वा अन्ते अस्ति? अत्र
अन्ते अस्ति। अन्ते अस्ति। पञ्चमोऽध्यायः आम्, आम्, पञ्चमोऽध्यायः आम् तत्र प्रथमः किमस्ति सकारः पञ्चमोऽध्याय उत्तमं तर्हि भवतां समीपे अस्ति चेत् उद्घाटयतु तत्र द्रक्ष्यामः तत्र कानि उदाहरणानि सन्ति प्रथमम् उदाहरणं किं बालः तत्र तर्हि गुरुराज महोदय न तु अस्माकं यद् ज्ञानमस्ति तम् अधिकृत्य न सूत्राणि अधिकृत्य वदतु इदानीं बालः तत्र इति प्रथमम् उदाहरणं बालः तत्र अस्ति वा भवतः समीपे पुस्तकम् अत्र किं कार्यं तत्र रुका प्रथमं सोपानं किं बालस् इत्यस्य चिन्तनम् आवश्यकं इदानीं किं तत्र ससजुषोः रुः इति सूत्रस्य उपयुज्य तत्र रेफः भवति तत्र बालर् तत्र भवति तदनन्तरं खर् व्यञ्जनमस्ति खरवसानयो विसर्जनीयः सूत्रस्य प्रसक्तिः अस्ति तत्कारणात् तत्र विसर्गः भवति बालर् तत्र बालः तत्र भवति उत्तमं तदनन्तरं तत्र विसर्जनीयस्य सह सूत्रस्य प्रसक्तिः अपि अस्ति तत्कारणात् खरि अस्ति इत्यस्मात् कारणात् आमां तत्र विसर्गस्य स्थाने सकार आगच्छति बालस् तत्र भवति तदनन्तरं पदमेलनार्थं बालस्तत्र भवति उत्तमं बहु उत्तमम् एतादृशमेव सूत्रस्य स्मरणमपि भवतु सर्वेषाम् उत्तमं तर्हि अग्रे विद्यामहोदय अग्रिमम् उदाहरणं किमस्ति शीतलम् रामः च अस्ति इति मम पुस्तके आम् महोदय रामः च किं भवति तत्र अस्तु प्रथमम् अस्ति विसर्गस्य स्थाने रामः सु इति रामसु इति अनन्तरं रामस् इति आगच्छति रामस् अनन्तरं सूत्रस्य ससजुषोः रुः इति सूत्रस्य प्रसक्तिः कथं किं वदति तत् सूत्रं किं वदति सकारस्य सजुषोः त्यजतु सः स्थाने रुः आदेशः परन्तु अन्यत् किमपि निमित्तमस्ति वा खरि परे तावत् किमपि नास्ति उत्तमं सूत्रे स्पष्टतया न दत्तं परन्तु परिभाषासूत्रेण वयम् अवगन्तुं शक्नुमः सः पदस्य अन्ते सः स्थाने रकारः तर्हि एतस्मात् अनन्तरं कः वा वर्णः भवेत् इत्यस्य विषये किमपि निमित्तं नास्ति किमपि न उत्तमम् अनन्तरं सूत्रम् अस्ति कसानयोर्विसर्जनीयः खरवसानयोर्विसर्जनीयः क्षम्यतां करवसानयोर्विसर्जनीयः तस्य स्मरणं कथं वा भवेत् खर् अवसानं खर् अवसाने खर् इति एकः प्रत्याहारः अवसानम् इति अन्यत् किमपि भवितुमर्हति द्वयोः तर्हि खरवसानयोः किं विसर्जनीयः उत्तमं तर्हि आहत्य खरवसानयोर्विसर्जनीयः रकारस्य स्थाने विसर्गः अनन्तरं किम् अस्ति विसर्जनीयस्य सः इति विसर्गस्य स्थाने सकारः विसर्जनीयस्य सः तत्र तु कोऽपि भ्रमः नास्ति विसर्गस्य स्थाने सकारः अत्र खर् परे चकारः अस्ति चकारः खर् वर्णीयः तन्निमित्ते तन्निमित्ते चकारः स्थाने
विसर्गस्य स्थाने सकारः। इदानीं किं? रामः च। रामश्च। रामश्च पदमेलनम् एव। रामश्च। तावदेव अन्यत् किमपि कार्यं भवितुं नार्हति अत्र? मध्ये अस्ति। श्चुत्वसन्धि भवितुम् अर्हति। आम्, चकारस्य प्रभावेन श्चुः प्रभावेन स्तुः स्थाने श्चुः आदेशः। तो रामश्च इति फलितरूपम् अस्ति, रामश्च। उत्तमम् उत्तमं। तर्हि एतादृशी प्रक्रिया स्पष्टम्। अग्रिमं जयकृष्णमहोदय, अग्रिमम् उदाहरणं। कृष्णच्छात्रः। कृष्णच्छात्रः पूर्वरूपम् अस्ति कृष्णस् छात्रः। क्षम्यताम्, वदतु अत्र। छात्रः महोदय उच्चैः वदतु। कृष्णश्छात्रः श्रूयते वा? श्रूयते। एकनिमेषं, मम अत्र टङ्कणे कश्चन क्लेशः। अत्र विण्डोस् मध्ये कथं वा ऋकारस्य लेखनं भवति? Alt R. Alt R No, वा? Shift R. तत्तु केपिटल् भवति न? Control right Alt R. कंट्रोल् अस्ति वा महोदय? टिल्डा आर्। टिल्डा आर्? नो टिल्डा, नो नाट् टिल्डा, टिल्डा आर् तत्र भवति, लिपिका मध्ये भवति तत्र। लिपिका नास्ति अत्र मम समीपे। अस्तु, तर्हि कृष्णच्छात्र इति तावत् चिन्तयित्वा वदतु भवानेव। प्रथमसूत्रमस्ति ससजुषो रुः। तस्य कारणे सकारस्य ऋकारः आदेशः। कृष्ण छात्रः छात्रः। Left Shift R एव किल महोदय? द्रक्ष्यामि। तर्हि एतत् क्रू अस्ति इति चिन्तयित्वा अग्रे सरेम। अनन्तरं द्वितीयसूत्रमस्ति छात्रः इति। छात्रः खकारे अन्तर्भूतः। खरवसानयोः विसर्जनीयः इति सूत्रः। सूत्रस्य निमित्तं विसर्गः आदेशः। एकनिमिषं क्षम्यतां महोदय, मया भवान् इक् इति कृत्वा कृतवान्, ख इति करोतु, इक् इति न। तर्हि कृष्ण इत्यस्य स्थाने आरम्भे किं जातं? पुनरेकवारं वदतु महोदय। कृष्णश्छात्रः। अग्रे किं? ससजुषो रुः। तेन किं? तेन निमित्तं सकारस्य स्थाने रु आदेशः, कृष्णछात्रः इति। अनन्तरं खरवसानयोः विसर्जनीयः इति सूत्रस्य निमित्तं रकारस्य स्थाने विसर्गः आदेशः। अनन्तरं विसर्जनीयस्य सः विसर्गस्य स्थाने सकारादेशः, कृष्णश्छात्रः। अनन्तरं च्युत्वसन्धिनिमित्तं सकारस्य शकारः आदेशः, कृष्णश्छात्रः। उत्तमम्। एतत् अन्तिमं रूपं। बहु उत्तमं। तर्हि खरवसानयोः विसर्जनीयः इति न वक्तव्यं। सूत्रं तु खरवसानयोर्विसर्जनीयः। सूत्रे सन्धिमपि आवश्यकः। अस्तु, अग्रे शैलजा पेम्माराजु महोदय, अग्रिमम् उदाहरणं। डयमानः टिट्टिभः। एकनिमिषं, कः प्रश्नः? विसर्गसन्धेः सूत्रं
कुत्र दत्तानि सूत्राणि? विसर्गसन्धिविषये आम्। अस्माभिः इदानीमेव पठितानि। कः प्रश्नः भवतः? सन्धिपुस्तके इति पुस्तके कुत्र दत्तानि? पुस्तके सन्ति। कुत्र सन्ति इति अग्रिमे अवशिष्टे परिशिष्टे अस्ति। प्रथमः पाणिनेः क्रमः इति लिखितमस्ति खलु, तत्र गच्छतु। Towards the end there is one appendix called idamatra jnatavayam iti parishishtaः सन्ति. Can you see my book? Yes. This way. Okay. There you'll get it all sutras are there. Tari dayamanah tittibah इत्युक्ते किं कोऽपि जानाति वा? टिट्टिबः नाम बर्ड आमामां कश्चन पक्षिः टिट्टिबः डयमानः इत्युक्ते सः डयते। शानच् सत्यं। डयमानः टिट्टिबः डयमानः डयमानस् प्रथम सोपाने डयमानस् टिट्टिबः द्वितीय सोपाने सकारस्य स्थाने रकारः आदेशः भवति ससजुषोः रुः सूत्रस्य प्रसक्तिः। तृतीय सोपाने रकारस्य स्थाने विसर्गः आदेशः भवति खरवसानयोर् विसर्जनीयः सूत्रस्य प्रसक्तिः। बहु उत्तमम्। तृतीय सोपाने रामः डयमानः टिट्टिबः विसर्गस्थाने पुनर् सकारः आदेशः भवति विसर्जनीयस्य सः सूत्रस्य प्रसक्तिः। डयमानस् टिट्टिबः डयमानस्टिट्टिबः वर्णमेलनं डयमानश्टिट्टिबः श्चुत्वसन्धि प्रसक्तिः। श्चुत्वा सकारस्य स्थाने शकारः आदेशः भवति। कः सन्धिः सः केन सूत्रेण? श्चुत्वसन्धि। श्चुत्वसन्धिं भूत्वा तु शकारः भवति, तन्निमित्तमपि अत्र भिन्नं भवेत्। अत्र टकारः अस्ति ष्टु मध्ये। श्चुत्वसन्धि। श्चुत्वसन्धि उत्तमं। तर्हि षण्मुखशकारः मूर्धन्यशकारः उत्तमं। तर्हि एतत् अन्तिमं रूपम्। तर्हि अत्र निमित्तद्वयं विकल्पद्वयं दत्तमस्ति अत्र। विकल्पः कथं वा दत्तमस्ति अत्र? विकल्पेन न महोदय, पूर्वमपि तादृशमेव दत्तवन्तः। विकल्पः नास्ति नास्ति अत्र खलु? विकल्पं नास्ति महोदय। आम् प्रक्रिया अस्ति। आम् सोपानम् अस्ति, मध्यस्थसोपानम्। उत्तमं। तर्हि समयः जातः। तर्हि अन्येषां कृते एकवारं 5 निमिषं सर्वे स्थातुं शक्नुवन्ति वा? तर्हि अत्र अग्रिमम् उदाहरणं युबि महोदय वदतु। महोदय समयः जातः अस्ति वा? 5 निमिषं यावत् अस्ति वा नास्ति? भवान् 5 निमिषं यावत् स्थातुं शक्नोति वा? कुत्रापि गन्तव्यं? गन्तव्यमस्ति वा? अस्तु तर्हि अत्र स्थगयामः। अग्रिमायां कक्षायाम् अग्रे सरेम। तत्र अन्यानि अपि सूत्राणि सन्ति। सकारस्य शकारस्य विषये वा शरीति सूत्रमस्ति।
तस्य पठनम् अग्रिमायां कक्षायां कुर्मः। वाशरी इति कुत्र अस्ति? अत्र अस्ति। एतस्य पठनमपि न अभवत्। तर्हि अत्र स्थगयामः। अन्तिमाम् अद्य वयम् आरम्भिकी प्रार्थनामपि न कृतवन्तः। किम् अभवत् तत्र? तर्हि कश्चन द्वे अपि प्रार्थने वदतु कृपया। शैलजा महोदय, पेम्माराजु महोदय अस्ति वा? ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरि ओम्। हरि ओम्। सर्वेभ्यः नमः। पुनर्मिलामः अग्रिमायां कक्षायां। धन्यवादाः। नमस्कारः। धन्यवादः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय।